एकोनषष्टितमः सर्गः लक्ष्मणागमनविगर्हणम्। अथाश्रमादुपावृत्तमन्तरा रघुनन्दन परिपृच्छ सौमित्रिं रामो दुःखादिदं वचः तमुवाच किमर्थं त्वमागतोपास्य मैथिलीं यदा सा तव विश्वासाद्वने विरहिता मया दृष्ट्वैवाभ्यागतं त्वां मे मैथिलीं त्यज्य लक्ष्मण शङ्कमानं महत्पापं यत्सत्यं व्यथितं मनः स्फुरते नयनं सव्यं बाहुश्चहृदयं च मे दृष्ट्वा लक्ष्मणदूरे त्वां सीताविरहितं पथि एवमुक्तस्तु सौमित्रिर्लक्ष्मणः शुभलक्षणः भूयो दुःखसमाविष्टो दुःखितं राममब्रवीत् न स्वयं कामकारेण तां त्यक्त्वा मिहागतः प्रचोदितस्तयैवोग्रैस्त्वत्सकाशमिहागतः आर्येणेव परिकृष्टं हासीते लक्ष्मणेति च परित्राहीति यद्वाक्यं मैथिल्यास्तच्छ्रुतिगतं सा तमार्तस्वरं श्रुत्वा तव स्नेहेन मैथिली गच्छ गच्छेति मामाह रुदती भयविह्वला प्रचोद्यमानेन मया गच्छेति बहुशस्तया प्रत्युक्ता मैथिली वाक्यम् इदं त्वत्प्रत्ययान्वितं न तत् पश्याम्यहं रक्षो यतस्य भयमावहेत निर्वृता भयनास्त्येतत् केनाप्येवमुदाहृतं विगर्हितं च नीचं च काच्छमार्योऽभिधास्यति त्राहीति वचनं सीते यस्त्रायेत् त्रिदशानपि किन्निमित्तं तु केनापि भ्रातुरालम्ब्यमेश्वरम् राक्षसेनेरितं वाक्यं त्राहि त्राहीति शोभने विश्वरं व्याहृतं वाक्यं लक्ष्मणत्राहि मामिति न भवत्या व्यथाकार्या कुनारी जनसेविता अलं वैक्लव्यमालम्ब्य स्वस्था भवनिरुत्सुका न सोऽस्ति त्रिषु लोकेषु पुमान्यो राघवं रणे जातो वा जायमानो वा संयुगे यः पराजयेत् न जय्यो राघवो युद्धे देवैः शक्रपुरोगमैः एवमुक्त्वा तु वैदेही परिमोहितचेतना उवाचाश्रूणि मुञ्चन्ति दारुणं मामिदं वचः भावो मयि तवात्यर्थं पाप एव निवेशितः विनष्टे भ्रातरि प्राप्तुं न च त्वं मामवाप्स्यसि सङ्केताद् भरतेन त्वं रामं समनुगच्छसि क्रोशन्तं हि यथात्यर्थं नैनमभ्यवपद्यसे रिपुः प्रच्छन्नचारी त्वं मदर्थमनुगच्छसि राघवस्यान्तरं प्रेप्सुः तथैनं नाभिपद्यसे एवमुक्तो हि वैदेह्या संरब्धो रक्तलोचनः क्रोधात् प्रस्फुरमाणोष्ठम् आश्रमादस्मि निर्गतः एवं ब्रुवाणं सौमित्रिं रामः सन्तापमोहितः अब्रवीद्दुष्कृतं सौम्य तां विना यत्त्वमागतः जानन्नपि समर्थं मां रक्षसां विनिवारणे अनेन क्रोधवाक्येन मैथिल्या निःसृतो भवान् न हि ते परितुष्यामि त्यक्त्वा यदसि मैथिलीं क्रुद्धायाः परुषं वाक्यं श्रुत्वा यत्त्वमिहागतः सर्वथा त्वमनीतन्ते सीतया यत् प्रचोदितः क्रोधस्य वशमापन्नो न अकरो शासनं मम असौ हि राक्षसश्चेते शरेणाभिहतो मया मृगरूपेण येनाहमाश्रमादपवाहितः विकृष्य चापं परिधाय सायकं सलीलबाणेन च ताडितो मया मार्गीन् तनून् त्यज्य स विक्लवस्वरो बभूव केयूरधरः स राक्षसः शराहतेनैव तदार्तया गिरा स्वरं ममालम्ब्य सुदूरसंश्रवम् उदाहृतं तद्वचनं सुदारुणं त्वमागतो येन विहाय मैथिलीम् इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां लक्ष्मणविग्रहणं नाम एकोनषष्टितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।